Recording in progress. अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। पूर्वमीमांसा द्वादशकक्ष्यायां पूर्वमीमांसा ग्रन्थे प्रथमः पाठः। तत्र पूर्वमीमांसाशास्त्रपरिचयः। आदौ पाठितस्य भागस्य विद्यार्थिना पारायणं, छात्रया पारायणं। प्रस्तावना। पूर्वमीमांसा शास्त्रपरिचयः। प्रस्तावना। मीमांसा दर्शनं पूर्वोत्तरमीमांसा भेदेन चास्ति द्विविधम्। तत्र भिन्नं द्विविधं च। भिन्नं द्विविधं च। तत्र पूर्वमीमांसा दर्शनं चास्ति खलु जैमिनिमुनिना प्रणीतम्। उत्तरमीमांसां ज्ञानकाण्डस्वरूपां रचितवान् चिरजीवनसम्पत्तिमान् भगवान् व्यासः। तत्र वेदान्तर्गत यज्ञयागस्वरूपकर्मकाण्डसम्बन्धे समुपस्थितानां विरोधिवचननिचयस्वरूपाणां वाक्यानां समन्वयात्मिक्या दृष्ट्या च एकवाक्यता संस्थापनमेव अस्य दर्शनस्य मुख्यमुद्देश्यम्। तादृशस्य दर्शनशास्त्रस्य अत्र कश्चन परिचयः दीयते। कुर्वन्नेवेह कर्माणि जिजीविषेच्छत गुंसमाः इति ईशावास्यस्य मन्त्रम् इति कर्ममार्गप्रदर्शकम् इदं पूर्वमीमांसादर्शनसम्बन्धावच्छिन्नं मन्त्रात्मकं वाक्यम्। अस्मिन् मते कर्मण एव अभ्युदयनिश्रेयसयोः समुत्पत्तिजनकत्वेन तस्यैव प्राधान्येन सर्वतोभावेन च निरूपणीयत्वम् अवगम्यते। कर्मणा समुत्पन्नं धर्माधर्मपरपर्यायभूतम् अपूर्वं धर्माधर्म अपरपर्याय, धर्माधर्मापर। धर्माधर्म अपरपर्यायभूतम् अपूर्वमेव साक्षात् कर्मजन्यफलजनकं भवतीति निर्वादितम् इदं विषयजातम्। विचारस्य अस्य निर्विवादितमिदं। निर्विवा करेक्शन करो। निर्विवादितम् इदं विषयजातम्। अस्य विचारस्य सर्वत्रैव पूर्वमीमांसादर्शनग्रन्थेषु निरूपणीयत्वेन विशेषतोऽयं विचारः सर्वप्राथम्येन अस्माभिः तत्रैवानुभूतो स्मृतिपथेत नीयते। अयं खलु मीमांसाशब्दोल्लेखोऽपि संहिताब्राह्मणग्रन्थेषु एव मिलतीत्यपि न तिरोहितम् अस्ति केषामपि पूर्वमीमांसाविदुषाम्। मीमांसाशब्दार्थविचारः। तत्र मीमांसाशब्दः पाणिनीयव्याकरणानुरोधेन मा धातोः जिज्ञासार्थकात् सन्प्रत्यये तदन्तात् स्त्रियाम् अम्प्रत्यये ततश्च टाप्रत्ययेन निष्पन्नः विचारमर्थं ब्रूते। तथा च विचारशास्त्रम् इति मीमांसाशब्दार्थः फलति। सोऽयं मीमांसाशब्दः प्रथमः छान्दोग्योपनिषदि मीमांसाशब्दः प्रथमं छान्दोग्योपनिषदि विमर्शपूर्वकव्याख्यानार्थे प्रवृत्तो दृश्यते। इममेव अर्थं स्वीकृत्य संहिता ब्राह्मण उपनिषदात्मक राशिप्रतिपादित गूढार्थप्रकाशनपरेषु ग्रन्थेषु मीमांसाशब्दः प्रचलितो अभूत्। पूर्वमीमांसाशास्त्रस्य महत्त्वम्। मीमांसा नाम वेदार्थविचारः, स च वेदार्थनिर्णयार्थः। तस्य च प्रयोजनं साङ्गस्य धर्मस्यानुष्ठानद्वारा स्वर्गादिप्राप्तिः। कर्मानुष्ठानार्थम् अपेक्षितं वेदार्थज्ञानं मीमांसाशास्त्रं विना व्याकरणेन निरुक्तादिना वा न सम्भवति। यद्यपि आदितत्त्वस्य वेदवाक्यार्थश्रवणसमनन्तरम् एव कश्चिदर्थः प्रतिभाति, तथापि सः किमपि बाधितः अबाधितः वा, किं स एव तत्र विवक्षितः उत अन्यः इत्यपि संशयनिरासो मीमांसाशास्त्रं विना न सम्भवति, न भवितुमर्हति। तथा हि उदाहरणत्वेन अक्ताः शर्करा उपदधाति इति वैदिकं वाक्यमुपलभ्यते। तत्र शर्करापदस्य लोष्टखण्डकाः इत्यर्थः। अक्ताः इत्यनेन तेषाम् अञ्जनं कर्तव्यं, कृताञ्जनानां च उपाधानं कर्तव्यम् इति अवगम्यते। उपाधानं नाम राशिरूपेण घटनाविशेषः।
तत्र अत्र च अञ्जनं नाम राशिरूपेण घटनाविशेषः। अत्र च अञ्जनं द्रवद्रव्येणैव भवति, न वालुकादिभिः इति सर्वविदितं। तत्रैव सन्देहो भवति केन द्रवद्रव्येण अञ्जनं कर्तव्यम्। अनेकानि द्रवद्रव्याणि विद्यन्ते, यथा तैलं, जलं, घृतादिकम्। अयं च सन्देहो न व्याकरणाध्ययनमात्रेण निरस्तो भवितुमर्हति। मीमांसाशास्त्रात् अन्तरम् हे अन्तरं शास्त्राध्ययनमन्तरा मीमांसाशास्त्राध्ययनमन्तरात् तु अस्य हे करेक्शन करो, हाँ, फिर कल भी यही पढ़ोगे। तु अस्य सन्देहस्य परिहारो मीमांसा शास्त्राध्ययनमन्तरात् त्वस्य सन्देहस्य मीमांसाशास्त्राध्ययनमन्तरा तु अस्य सन्देहस्य परिहारो न अवलोक्यते। मीमांसाशास्त्रे हि प्रथमाध्यायस्यान्ते सन्दिग्धेषु वाक्यशेषात् इति सूत्रे अक्ताः शर्करा उपदधाति इत्यत्र तद्वाक्यानन्तरं श्रुतेन तेजो वै घृतम् इति वाक्यशेषेण घृतस्य स्तुतिः क्रियते। तथा च अनेन घृतेन किमपि कर्तव्यं पूर्वं च अञ्जनं कर्तव्यम् इति बोधितं भवति। केन साधनेन इति साधनं किमपि द्रवद्रव्येण च अपेक्षते। एवं च नष्टाश्वदग्धरथन्यायेन उभयोः अपि परस्परसम्बन्धात् घृतेनैव अञ्जनं न तैलादिना इति निर्णयः सिद्धो भवति इति निरूपितम्। अतश्च मीमांसाशास्त्राध्ययनम् अनिवार्यम् इति विज्ञायते। अनन्तरं वेदस्य अपौरुषेयत्वविचारः। वेदः संहिता, ब्राह्मणम्, आरण्यकम्, उपनिषत् इत्येवं रूपेण विस्तृतः वर्तते। तत्र अयं वेदः पुरुषनिर्मितः न। पुरुषस्य इदं पौरुषेयम्, न पौरुषेयम् अपौरुषेयम्। पुरुषबुद्ध्या निर्मितं न भवति। काव्यादिकं, शास्त्रग्रन्थादिकम्, अन्यत् सर्वमपि पुरुषबुद्ध्या पुरुषेण निर्मीयमाणं भवति। अत्र तु वेदः केनापि पुरुषेण न निर्मितः, अतः अपौरुषेयः। महापुरुषेणापि न निर्मितः, अतः अपौरुषेयः। अपौरुषेयः अतः नित्यः। योऽपि कोऽपि निर्मितः भवति चेत् सः अनित्यः भवति, कदाचित् नाशो सिद्धः। पूर्वं नासीत्, इदानीम् उत्पन्नः, अग्रे कदाचित् विनङ्क्ष्यति, अतः अनित्यो भवति। अपौरुषेयः इति चेत् तदानीं वेदः नित्यः भवति। अस्माकं भारतीय परम्परायाः मूलं स्रोतः एव वेदः। अस्माकं यत् ज्ञानं वर्तते, विज्ञानं वर्तते, विशेषतो ज्ञानं विज्ञानं सत्यभूतं ज्ञानं ज्ञानं ज्ञान विज्ञानयोः द्वयोः अपि एकं स्रोतः मूलम् अपेक्षितं, सः मूलः वेदः। योऽयं वेदः नित्यः। वेदः खलु अस्माकं खल्वस्माकम् इति स्यात्, खल् यस्माकम् इत्यस्ति।
यकारः न स्यात् तत्र ग्रन्थे वकार वकारः स्यात्। वेदः खलु अस्माकं ज्ञानविज्ञानयोः आदिमः आदिमः स्रोतः। स्रोतः आदिमः स्रोतः वेदः। अतएव विश्वस्य आदिमं किमपि स्रोतोस्थानम् अस्ति चेत् सः वेदः। अयमेव विश्वस्य सर्वसम्मतम् आदिमं साहित्यम्। एतस्मात् आदिमं किमपि अन्यत् साहित्यमेव नास्ति। एतदेव आदिमं साहित्यम्। एतस्मात् आदिमात् साहित्यादेव सम्पूर्णं विश्वम्। परमात्मा अपि क्षीरसागरे शयानः वटपत्रशायी सृष्टिं चिन्तयन् विश्वस्य वेदशब्देभ्य एवादौ निर्ममे। वेदशब्देभ्यः एव पूर्वं यथा सृष्टिः आसीत् तथा सृष्टिं करोति। अतः वेदसाहित्यम् आदिमं साहित्यम्। आदिमम् इत्यपि न वक्तुं शक्यते, नित्यं साहित्यम्। एतद् विषये सर्वेषां सम्मतिः अस्ति, अत्र विवादः नास्ति। यतोहि अस्य साहित्यस्य आदिः कोऽपि न उपलभ्यते। अनेन निर्मितः, अनेन विलिखितः, अनेन सम्पादितः इति किमपि न लभ्यते। अतः इदम् आदिमं साहित्यम्। अतः अस्य सर्वविदिते महत्त्वेः किमपि कथनं दिवाप्रज्वलनम्। सर्वेषां कृते इदं विदितम् आदिमं साहित्यमिति। एतस्मिन् विषये कोऽपि किमपि कथयति चेत् इदं तु तस्मात् ऋषिणा सृष्टम्, एतद्वाक्यम् एतस्मात् आगतम्, अनेन लिखितम् इत्यादि उच्यते चेत् तत् दिवादीपवत्। दिवायां दीपं दर्शयित्वा अहम् एकस्य प्रदर्शनं करोमि इति उच्यते चेत् यावदाश्चर्यं भवति तावदाश्चर्यम्। अतः दिवादीपवत् सर्वविदिते एतस्मिन् महत्त्वे, नाम अपौरुषेयत्वम् इत्याकारक महत्त्वे कोऽपि किमपि वदति चेत् तदानीं तत् दिवाप्रज्वलनमिव। आस्तिकदर्शनेषु नास्ति किमपि वेदप्रामाण्यविषये संशयस्थानम्। आस्तिकदर्शनं यद्वर्तते षड्दर्शनानि, द्वौ तर्कौ द्वे साङ्ख्ये द्वे मीमांसे इति तत्र कुत्रापि एतस्य वेदप्रामाण्यविषये कुत्रापि संशयः नास्ति। वेदः प्रमाणं, वेदः आदिमं प्रमाणं, वेदस्य किमपि आरम्भः नास्ति इत्येतस्मिन् विषये संशयः एव नास्ति। वेदप्रामाण्यम् अङ्गीकृत्य एव एतत् सर्वमपि शास्त्रं प्रवर्तमानं भवति। अतः संशयस्थानं वेदप्रामाण्यविषये नास्ति। तानि वेदरचनाविषये पूर्णमतभेदमुपस्थापयन्ति। वेदरचनाविषये पूर्णमतभेदं, स्वकीयमतभेदम् उपस्थापयन्ति, परन्तु वेदः अपौरुषेयः इत्येतस्मिन् विषये कस्यापि तत्र विवादः नास्ति। तद् महत्त्वविषये, वेदस्य विषये इत्यर्थः। अतः आदिमं साहित्यम्।
मतभेदं कथमुपस्थापयन्ति तद्वक्ति एकः नैयायिकः सः वेदः पौरुषेयः इति वदति कः पुरुषः इति चेत् महापुरुषः ईश्वरः तन्निर्मितः वेदः इति सः वदति सः पुरुषः ईश्वरः ईश्वरेण पुरुषेण निर्मितः वेदः अतः वेदः पौरुषेयः महापौरुषेयः नैयायिकाः स्वकीयेन अनुमान अस्त्रेण तस्य इमां पौरुषेयतां प्रमाणयन्ति वेदः महत्तमं साहित्यम् इत्येतस्मिन् विषये विवादो नास्ति परन्तु महत्तम साहित्य विषये पौरुषेय अपौरुषेय विषये आस्तिक दार्शनिकाः अपि स्वकीयं मतम् उपस्थापयन्ति तत्र नैयायिकाः अस्य वेदस्य पौरुषेयत्वं साधयन्ति तदपि अनुमानप्रमाणेन वेदः ईश्वरप्रणीतः पौरुषेयतां प्रमाणयन्ति तेषाम् अनुमानस्य अयं प्रकारः वेदः पौरुषेयः वाक्यत्वात् महाभारतादिवत् यथा महाभारतादिवाक्यं व्यासेन महर्षिणा आरचय्य श्लोकरूपेण संस्थापितं तथा छन्दोबद्धरूपेण वेदवाक्यानि पुरुषेण केनापि निर्मितः सः पुरुषः अहं न भवितुमर्हामि भवान् न भवितुमर्हति भवती न भवितुमर्हति अन्यः योऽपि कोऽपि न भवितुमर्हति अतः अस्माभिः सर्वैरपि अन्यः कश्चित् महापुरुषः योऽयम् ईश्वरः तेन निर्मितः अतः ईश्वरबुद्धिप्रणीतः इति तेषाम् अभिप्रायः भवद्बुद्ध्या न भवति तद्बुद्ध्या न भवति अपि तु महापुरुषबुद्ध्या ईश्वरबुद्ध्या निर्मितः अतः सः महापुरुषः अतः सः ईश्वरः इति ते अनुमानेन साधयन्ति अद्वैतिनः वेदान्तिनः पौरुषेयत्वं न मन्वते परं तेषाम् अपौरुषेयता मीमांसापेक्षया विचित्रैव वेदान्तिनः अपि अपौरुषेयत्वं वदन्ति यथा मीमांसकाः पुरुषनिर्मितो नास्ति खलु परन्तु एतेषां अपौरुषेयत्वं मीमांसापेक्षया किञ्चित् भिन्नम् विचित्रैव तेषां मते पौरुषेयशब्दार्थः केनचित् पुरुषेण अन्यप्रमाणसाहाय्येन रचितत्वमिति वेदो नास्त्येवं विधः अतः अत एव अपौरुषेयः केषाञ्चित् अन्येषां प्रमाणानां साहाय्येन सह रचितः नास्ति एवं सत्यपि वेदान्तिनः अनेन समम् ईश्वरस्य रचयितृरूपेण सम्बन्धं स्वीकुर्वन्ति इदमेव तेषां मीमांसया सह वैमत्यम् केनचित् पुरुषेण अन्यप्रमाणेन प्रमाणसाहाय्येन रचितत्वमिति पौरुषेयत्वम् पौरुषेयं नाम पुरुषनिर्मितं केनचित् पुरुषेण निर्मितं पुरुषेण निर्मितं चेत् पुरुषेण केनचित् प्रमाणेनैव खलु निर्मीयते इति ते पौरुषेयत्वं पुरुषेण केनचित् प्रमाणसाहाय्येन रचितत्वम् इति वदन्ति
अतः सः अपौरुषेयः इति। परन्तु एते केषाञ्चिदन्येषां प्रमाणानां साहाय्येन सह न रचितः। सः अपौरुषेयः। एते नाम केषाञ्चित् प्रमाणेन अन्येन साहाय्येन इति चेत् साहाय्यं कस्य? ईश्वरस्य इति। तदपि एते न स्वीकुर्वन्ति। अनेन समम् ईश्वरस्य रचयितृरूपेण सम्बन्धं स्वीकुर्वन्ति एते वेदान्तिनः। ते तु ईश्वरमपि नाङ्गीकुर्वन्ति। पौरुषेयः इति चेत् पुरुषेण अन्येन प्रमाणेन निर्मितमित्यर्थः, पुरुषबुद्ध्या इति। अत्र पुरुषः कः इति चेत् ईश्वरः, तत्साहाय्येन निर्मितम् इति स्वीकुर्वन्ति वेदान्तिनः। एते मीमांसकाः पुरुषेण ईश्वर साहाय्येन निर्मितम् इत्यपि नाङ्गीकुर्वन्ति। नित्यः वेदः पुरुषबुद्ध्या निर्मितः इत्यपि नाङ्गीकुर्वन्ति। पुरुषः इति चेत् ईश्वरबुद्ध्या इत्यर्थः। अपौरुषेयः इति चेत् पुरुषबुद्ध्या निर्मितो नास्ति, पुरुषबुद्धिर्नास्ति, तर्हि तु महापुरुषबुद्धिः ईश्वरेण साहाय्येन इत्यर्थः। तद् वेदान्तिनः अङ्गीकुर्वन्ति। ते तु वेदान्तिनः, एते तु तदपि नाङ्गीकुर्वन्ति। किमर्थमिति चेत् तस्य निश्वसितं वेदाः इति वाक्यं। तस्य ईश्वरस्य निश्वसितं निश्वासरूपं वेदः। परमपुरुषः वेदं निश्वासरूपेण उपपालयति। अतः परमपुरुषस्य निश्वासः एव वेदः इति चेत् परमपुरुषसाहाय्येन प्रमाणेन आगतः वेदः इत्यर्थः। तद् वेदान्तिनः अङ्गीकुर्वन्ति। एते मीमांसकाः ईश्वरसाहाय्यमपि नाङ्गीकुर्वन्ति। ईश्वरमेव नाङ्गीकुर्वन्ति खलु ते। अतः एतेषां मध्ये वेदान्ति मीमांसकानां मध्ये अपि पौरुषेय अपौरुषेय विषये किञ्चिदिव भेदः वर्तते। अपौरुषेय विषये किञ्चिदिव भेदः वर्तते। एतेपि अपौरुषेयं वदन्ति, तेपि अपौरुषेयं वदन्ति, परन्तु ते ईश्वरस्य साहाय्यम् अङ्गीकुर्वन्ति वेदान्तिनः। एते ईश्वरस्य साहाय्यं विना अङ्गीकुर्वन्ति इति अनयोर्मध्ये भेदः। पश्यन्तु, वेदान्तिनः अनेन समम् ईश्वरस्य रचयितृरूपेण सम्बन्धं स्वीकुर्वन्ति। इदमेव तेषां मीमांसया सह वैमत्यं। तेषां नाम वेदान्तिनां मीमांसया सह मीमांसाशास्त्र यद्वर्तते तया सह वैमत्यं, विमतिः, विरुद्धमतिः, भेदः इत्यर्थः। वस्तुतः एतावतो ज्ञानराशेः रचना केनापि पुरुषविशेषेण सम्भाव्यो नास्ति। वस्तुतः किमस्ति? केनापि पुरुषविशेषेण सम्भाव्यो नास्ति। कोऽपि पुरुषविशेषः एतादृशं वेदे उक्तं चिन्तनादिकं कृत्वा उपपादनं कर्तुं शक्नोति इति वक्तुमेव न शक्यते। सम्भवः एव नास्ति। तादृशं साहित्यं तत् वेदसाहित्यम्। अतः
पूर्व अभिहित अनुमान प्रकारः इव वेद अपौरुषेयतायाः साधकः अयम् अनुमान प्रकारः नास्ति दोषग्रस्तः। वेद अपौरुषेयतायाः साधकः अयम् अनुमान प्रकारः दोषग्रस्तः नास्ति। अतः वेदः अपौरुषेयः पुरुषबुद्धि अनिर्मितत्वात् पुरुषबुद्धि निर्मितत्वाभावात् किमपि वदन्तु। अतः तत्र दोषस्य सम्भवः नास्ति। वेद अपौरुषेयतायाः साधकः अनुमान प्रकारः दोषग्रस्तः न भवति। वेद अपौरुषेयत्वम् इत्याकारकं वर्तते एव, साधितमेव भवति। वेदस्य अध्ययनं सर्वं पूर्वाध्ययनपूर्वकं वेदाध्ययन सामान्यात् अधुनाध्ययनं यथा। वेदस्य अध्ययनं सर्वं पूर्वाध्ययनपूर्वकं गुरुः अध्यापयति, तस्मादेव वेदस्य अध्ययनं भवति। कथं चेत् अधुना अध्ययनं भवति। कथं? वेदाध्ययनत्वादेव एवं वेदस्य अध्ययनमेव एतादृशम् उच्चारण अनुच्चारण क्रमेण सः वेदभागः अध्यापितः भवति। अनुस्यूतरूपेण परम्परायाम् आयाति। गुरुः शिष्यः तच्छिष्यः एवं रूपेण परम्परा। तत् किञ्चिदपि इतस्ततः प्रच्युतिः न भवति, यतोहि स्वरादिकम् एवं वर्तते। तस्य पादक्रमः पदक्रमः पाठक्रमः जटाक्रमः घनपाठक्रमः इत्येवं रूपेण सर्वोऽपि क्रमः अस्ति। किञ्चिदपि स्वरव्यत्यासादिकमपि न भवति। तथा सः पाठः अनुस्यूतरूपेण आयाति। अतः तस्मिन् दोषस्य सम्भवः नास्ति। असम्भावितदोषः वेदः परम्परायाम् अनुस्यूतरूपेण आयाति। यदि पुरुष विशेषेण विशेषरूपेण ईश्वरोऽपि कल्प्यते, ततः तेन ईश्वरस्य किमपि गौरवम् अथवा वेदस्यैव गौरवम् उपजायते। सर्वज्ञेन ईश्वरेण कथमिव वेदरचनायां प्रवृत्तेन भाव्यम्। यदि कश्चित् सम्बन्धः इष्टः एवं चेत् ततः सः उपदेशकरूपेण भवितुं शक्नोति। अत एव योगदर्शने सः गुरूणां गुरुः इत्यधीयते। ईश्वरः महापुरुषः पुरुषविशेषः इत्येवं रूपेण कल्प्यते कैश्चिद्भिः। सः ईश्वरः पुरुषविशेषः इत्येवं रूपेणापि नास्ति, यतोहि न अस्मत्सदृशः अयम्। किमपि वेदस्य गौरवम् इति चेत् तदपि ईश्वरद्वारा एव भवति। सः महापुरुषः इति अङ्गीक्रियते, तेन निर्मितः इति उच्यते चेदपि तेन वेदस्य गौरवमेव, वेदस्य कदापि न्यूनता न भवति, अगौरवं न भवति, असन्मानं नास्ति। यदि पुरुषविशेषेण तेन ईश्वरेण
वेदः निर्मितः इत्येवं रूपेण नैयायिकाः अङ्गीकुर्वन्ति खलु तथा अङ्गीक्रियते ईश्वर साहाय्येन वेदः निर्मितः इत्येवं रूपेण उपपाद्यते तथापि वेदस्य अगौरवं नास्ति वेदस्य गौरव अतिशयः एव ईश्वर संबंधस्य तत्र विद्यमानत्वात् ईश्वर का संबंध है तो उसमें तो गौरव बढ़ना ही चाहिए उसको तो अपयश नहीं होगा इसलिए वेद के लिए भगवान का संबंध से गौरव ही होगा अगौरव तो नहीं होगा गौरवमेव उपजायते क्योंकि सर्वज्ञेन ईश्वरेण कथमिव वेद रचनायां प्रवृत्तेन भाव्यम् ईश्वर तो सर्वज्ञ है सर्वं जानाति सः किमर्थं वेद रचनां करोति विद्यमानं वेदम् अस्मत्कृते उपदिशति चतुर्मुखाय उपदेशं करोति चतुर्मुखः मनवे उपदिशति एवं रूपेण परम्परायाम् आयाति सः सर्वं जानाति चेत् तत्कृते वेदस्य आवश्यकता नास्ति वयं सर्वं न जानीमः अतः अस्मत्कृते वेदः अपेक्षितः अतः सृष्टिकार्यं चतुर्मुखाय अकथयत् अतः वेदम् उपदिदेश एतद् वेदस्य आधारेण भवान् सर्वं सृष्टिकार्यं करोतु वेदस्य उपदेशः परमपुरुषेण चतुर्मुखाय कृतः वेदस्य रचना न कृता रचनां किमर्थं करोति सः सर्वज्ञः किसी को कुछ उपयोग होना है तो रचना होगी किसी को अपने को उपयोग है ही नहीं बुद्धि को सर्वं जानाति किसी को चाहिए तो उसको उपदेश करने चतुर्मुखाय सः उपदेशं करोति यदि संबंधः इष्टः नाम ईश्वर संबंधः इष्टः वेदस्य कृते सः उपदेशकरूपेण भवितुमर्हति कस्य उपदेशकरूपेण वेदस्य उपदेशकरूपेण सः निश्वासरूपेण वेदस्य उपदेशमकरोत् चतुर्मुखः डिम्बः सः परमपुरुषस्य पुत्रः नाभिपद्मात् समुत्पन्नः सः चतुर्मुखः स्वकीयं सृष्टिकार्यदायित्वम् उपदिष्ट वेदानुगुणम् अकरोत् एवं ईश्वरस्य वेदे सम्बन्धः नाम सः नित्यः एव वेदः इत्यभिप्रायः अतएव योगदर्शने किमुक्तं गुरूणां गुरुः सः गुरूणां चतुर्मुखादीनां वेदोपदेष्टॄणां मन्वादीनाम् अयं गुरुः गुरूणां गुरुः गुरुः किं करोति उपदेशं करोति सः उपदिदेश यतोहि सर्वज्ञः सः अस्माकं गुरुः सर्वज्ञः नासीत् अतः वेदस्य अध्ययनं करोति परन्तु परमपुरुषः सर्वज्ञः अतः अध्ययनं न करोति विद्यमानं वेदम् उपदिशति अस्मत्कृते हिताय उपदिशति अतः परमपुरुषः परमकरुणामूर्तिः महत्या कृपया अस्मत्कृते वेदरूपं साहित्यम् उपदिदेश अतः उपदेशद्वारा परमपुरुषस्य सम्बन्धः वेदे स तु वेदः नित्यः एव अपौरुषेयः एव
अपौरुषेयतां प्रसाद्य मीमांसकैः स्वकीयं महल्लक्ष्यं साधितं नास्त्यत्र सन्देहः। अपौरुषेयत्वस्य साधनं कृत्वा मीमांसकैः स्वकीयं महत् लक्ष्यं, किं लक्ष्यं? वेदस्य अपौरुषेयत्वसाधनरूपं लक्ष्यं साधितं, तत्र सन्देहो नास्ति। यदि पुरुषस्य केनापि प्रकारेण प्रवेशः अत्र स्वीक्रियते ततः पुरुषसम्बन्धभवाः अनेके दोषाः अत्र प्रविश्य उपलक्ष्येरन्। पुरुष संबंध वेद में आ जाएगा तो पुरुष का अप्रतिपत्ति विप्रतिपत्ति अन्यथा प्रतिपत्ति सब दोष है ही। अभी का जो ग्रंथ रचना है, अभी इस ग्रंथ में ही कितना रचना में दोष है, हमारा पुरुष बुद्धि कृत दोष ही ना। तो ये सर्वे दोषाः समुत्पद्येरन् उपलक्ष्येरन्। अतः येन नास्तिकदर्शनैः अस्य व्यापकं प्रामाण्यम् उच्छिन्नं कृतं भवति। तदानीं नास्तिकाः ये वर्तन्ते तेषे अत्यन्तं व्यापकरूपेण अत्र विद्यमान विषयेषु बहुत्र एते खण्डनादिकं कुर्युः, उच्छेदादिकं खण्डनादिकं कुर्युः। इदानीं खण्डनं ते कुर्वन्ति चेदपि वयं स्पष्टरूपेण वदामः, इदं तु साहित्यं केनापि निर्मितं नास्ति, भगवता एतत् उपदिष्टं नित्यं साहित्यम्। नास्तिकदर्शनैः उच्यमान दोषादीनां च सम्भवः अस्मिन् वेदवाक्ये न भवितुमर्हति। नास्तिकास्तु वेदप्रामाण्य अनभ्युपगन्तारः, अतः ते वदन्ति आस्तिकाः वयं वेदस्य प्रामाण्यम् अङ्गीकुर्मः, परं विचारकुशलैः अमीभिः तदर्थम् अवसरो न दत्तः। अमीभिः दार्शनिकैः आस्तिकदार्शनिकैः तदर्थं नाम नास्तिकदार्शनैः दार्शनिकैः क्रियमाण प्रमाण उच्छेदार्थम् अवकाशः न दत्तः। भ्रान्तयश्च समूलोच्छेदम् उपशमिताः। ये केचन भ्रान्तयः भवन्ति तेषां भ्रान्तीनां च सर्वेषां मूलेन सह उपशमनं कृतं दार्शनिकैः आस्तिकदार्शनिकैः सर्वैः। अतः मीमांसकैः स्पष्टरूपेण अयं वेदः अपौरुषेयः इति स्फुटरूपेण साध्यते। तेन अस्माकं वेदसाहित्यस्य प्रामाण्यं स्थूणालिखनन्यायेन प्रस्थापितं भवति इत्यर्थः। तादृशः